तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। स्वागतम्। ॐ यस्य दर्शनमिच्छन्ति देवाः स्वाभीष्टसिद्धये तस्मै ते परमेशाय स्वागतं स्वागतं प्रभो। अद्य मे सफलं जन्म जीवनं सफलाक्रिया मेशान पाद्यं शुद्धाय कल्पये। ॐ एतत्पाद्यम् आदिगुरु अरुणगिरि योगीश्वराय नमः। अथ अर्घ्यः। पूर्वाक्षतसमायुक्तं बिल्वपत्रं तथा परं शोभनं षट्कोऽर्घ्यः आदिगुरु अरुणगिरि योगीश्वराय स्वाहा। अथ आचमनीयम्। ॐ मन्दाकिन्यास्तु यद्वारी सर्वपापो। इदम् आचमनीयो
स्नानियोदकम् आदिगुरु अरुणगिरि योगीश्वराय स्वधा अथ गन्धतैलम् ॐ स्नेहं गृहाण स्नेहेन लोकानां हितकारक सर्वलोकेषु शुद्धस्त्वं ददामि स्नेहमुत्तमम् अथ स्नानीयम् इदं सुशीतलं वारि स्वच्छं शुद्धं मनोहरम् स्नानार्थं ते मया भक्त्या कल्पितम् ॐ ह्रीं इदं स्नानियोदकम् आदिगुरु अरुणगिरि योगीश्वराय निवेदयामि चित्रपटाच्छन्न निजगुह्योरुतेजसे निरावरण विद्याय वासस्ते कल्पयाम्यहम् ॐ ह्रीं इदं वस्त्रम् आदिगुरु अरुणगिरि योगीश्वराय निवेदयामि सर्वलोकेषु शुद्धस्त्वं इदं गन्धतैलम् आदिगुरु अरुणगिरि योगीश्वराय निवेदयामि इदं सुशीतलं वारि स्वच्छं शुद्धं मनोहरम् स्नानार्थं देवराय निवेद अथ वस्त्रम् ॐ ह्रीं इदं सोमवर्णनैवेद्यम् आदिगुरु अरुणगिरि योगीश्वराय निवेदयामि ॐ समस्तदेवदेवे खण्डानन्द सम्पूर्णं गृहाणजलमुत्तमम् इदं पानार्थोदकम् आदिगुरु अरुणगिरि योगीश्वराय नमः ॐ सुप्रकाशो महादीपः सर्वतस्तिमिरापहः सबाह्याभ्यन्तरज्योतिर्दीपोऽयं प्रतिगृह्यताम् ॐ ह्रीं स्वभावसुन्दराङ्गाय नानाशक्त्याश्रयायते स्वर्णं भूषणं तुभ्यं कल्पयामि प्रसीद मे ॐ ह्रीं इदं स्वर्णाभरणम् आदिगुरु अरुणगिरि योगीश्वराय निवेदयामि आनन्दसौरभं पुष्पं गृह्यतामिदमुत्तमम् ॐ ह्रीं एतानि स्वचन्दनपुष्पाणि अथ बिल्वपत्रम् अथ धूपः ॐ वनस्पतिरसो दिव्यो गन्धाढ्यस्तु मनोहरः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् ॐ ह्रीं एष धूपः आदिगुरु अरुणगिरि योगीश्वराय नमः नमः अथ नैवेद्यम् ॐ नैवेद्यम्
नैवेद्यम् विविधम् देवम् भक्त्या गृहाण परमेश्वर। ॐ ह्रीम् इदम् सोपकरण नैवेद्यम् आदिगुरु अरुणगिरि योगीश्वराय निवेदयामि। ॐ समस्त देव देवेश सर्वतृप्तिकरम् परम् अखण्डानन्द सम्पूर्णम् गृहाण जलमुत्तमम्। ॐ ह्रीम् इदम् आय नमः। अथ पुनराचमनीयम्। ॐ उच्छिष्टमप्यशुचिर्वा यस्य स्मरणमात्रतः शुद्धिमाप्नोति तस्मै ते पुनराचमनीयकम्। आचमनीयोदकम् आदिगुरु अरुणगिरि योगीश्वराय स्वाहा। आरात्रिकम्। ॐ राजाधिराजाय प्रसह्य साहिने नमो वयम् वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। राजाधिराजाय प्रसह्य साहिने नमो वयम् वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो सहितम् नमामि भवम् भवानि सहितम् नमामि। ईश्वरो गुरुरात्मेति मूर्तिभेदं समर्पयामि। जगद्गुरो परमहंस नित्यानन्द स्वामिनः पादारविन्दयोः भक्तिसिद्धिः समेषाम् सहकुटुम्बानाम्। ज्योतिषोमात्मने नेत्रत्रयाय वौषट् सर्वकृत्रात्मने अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ज्ञानम् आपातालनभस्तरान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलीलसत्पूर्णेन्दुवाघ्नामृतैः अस्तोकामृतमेकमीशमनिशं रुद्रानुवाकान् जपन् ध्याये दीप्सितसिद्धये ध्रुवपदं निविरोऽभिषिञ्चे शिवम्। ब्रह्मण्डे कालाकपर्दा कलिलशिखला चण्डगोदण्डहस्ताः सर्वाश्रयातु धान्यः असौ यस्ताम्रो अर्णवृषुमङ्गलः ये क्षेमागुं रुद्राभितो दिश्यश्रिता सहस्रशोभैषागं भेडयीमहे असौ यो वसर्पतिनीरग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नुदहायः उदयमो अस्तु नीरग्रीवाय सहस्राक्षाय वीनुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नुवः अवदत्यधनुस्वगुं सहस्राक्षशतेषु ते निशील्य शर्यानामुका शिवो नः सुमना भव विज्जं धनुक्कपर्दिनो निशल्यो मानवागुमुदा अनेशन्नस्येषव आपुरस्य निषङ्गतिः याते हेतिर्मीदुष्टमहस्येव बभूव ते धनुः तयास्मान् विश्वपस्मयक्ष्मयानातताय दृष्टवे उभाभ्यामुत ते नमो बाहुभ्यान्तकालाय कालाय
सदाशिवाय श्रीमन्महादेवाय नमः तेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय कृषिमते पथीनां पतये नमो नमो बभ्युषाय विव्याधिने नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहतां पतये नमो नमो सिमभ्यो नक्तञ्जरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलोज्जाग्रभ्यश्च वो नमो नमः शिष्टभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो स्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगंहतीभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमः राधेभ्यो व्रातपतिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वकृभ्यश्च वो नमो नमः मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीघ्राय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमः तीक्ष्णेशवे चायुधिने च नमः य च हरित्याय च नमो लोप्याय चोलप्याय च नमः पूर्व्याय च शून्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पधुरमाणाय शरीरयानो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयधीराय प्रवरामहे मतिम् यथा नः शमसद्विपदे अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तयहन्तदे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्